अकारान्तपुल्लिङ्गः अस्मिन् भागे वयं सर्वनामशब्दाः इति विषयं पठामः पश्यन्तु अत्र केचन शब्दाः सन्ति बालकः विद्यालयः चषकः वृक्षः एतानि नामपदानि सन्ति अत्र पश्यन्तु एषः बालकः एषः वृक्षः एषः चषकः एषः विद्यालयः अत्र बालकः वृक्षः इत्यादि नामपदानी सन्ति एषः इति पदम् अपि अस्ति अत्र नामपदानी भिन्नानी सन्ति किन्तु एषः इति पदम् सर्वत्र समानम् अस्ति अतः एषः इति सर्वनाम पदम् अस्ति समीपस्थ वस्तु सूचनार्थम् एषः इति पदस्य उपयोगः भवति